सुप्रजा महालक्ष्मी पूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ भूयात् भूयो द्विपद्मा भयवरदाकरा। उत्तिष्ठोत्तिष्ठ श्रीनारायणी उत्तिष्ठ समुद्रराजतनया। उत्तिष्ठ पद्माक्षी पद्मनाभो मङ्गलं कुरु। श्रुत्यै नमोऽस्तु शुभकर्म फलप्रसूत्यै सर्वैश्वर्यं करम्। पद्मप्रिये पद्मिनी पद्महस्ते पद्मालये पद्मदलायताक्षी शरण्ये। नमोऽस्तु देवादिभिरश्चतायै नमोऽस्तु नन्दातवल्लभायै। श्रीमहालक्ष्मी तव सुप्रभातम्। सावित्री धात्री विधात्री अत्यादि प्रणवादि नमोन्ता चतुर्यन्ता मन्त्रा शरण्ये। हिरण्यरूपा स्वर्णमालिनी रजतप्रजा स्वर्णप्रभा। श्रीमहालक्ष्मी तव सुप्रभातम्। नमस्तेऽस्तु महामाये श्रीपीठे सुरपूजिते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते। शक्तै नमोऽस्तु सतप्रतनिकेतनायै। कृतवसति पद्मगा श्रीश्रियै नः शरण्ये। नमस्ते नमस्ते श्रीलक्ष्मी विष्णुपत्नी नमो नमः। लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीसौभाग्यधामेश्वरी। मातर्नमामि कमले कमलायताक्षे। श्रीलक्ष्मी वरदा विष्णुपत्नी श्रीमहालक्ष्मी प्रसीद सततं समतां शरण्ये शरण्ये। नमस्ते नमस्ते भगवती हरिवल्लभे। सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। श्रीमन्मन्दकटाक्षलब्धि विभव ब्रह्मेन्द्र गङ्गा कमले कमलाक्ष वल्लभे त्वं। करुणापूरतरङ्गितैरपाङ्गै श्रीमहालक्ष्मी तव सुप्रभातम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतप्रजा। चन्द्रां हिरण्मयीं लक्ष्मी जातवे मामापः। शुभां हिरण्यप्राकारं समुद्रतनयां पद्मासनास्थिते। देवी परब्रह्मस्वरूपिणी परमेशी। जगन्मातः महालक्ष्मी नमोऽस्तु ते। देवी साधु महाभागे महाभाग्यप्रदायकम्। श्वेताम्बरधरे देवी नानालङ्कारभूषिते। जगस्थिते जगन्माता महालक्ष्मी नमोऽस्तु ते। नमस्ते नमस्ते मन्त्रमूर्ते योगज्ञे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। नमस्ते नमस्ते श्री महालक्ष्मी तव सुप्रभातम्। नमस्ते गरुडारूढे ढोलासुरभयङ्करे। सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते। सरसिजनयने सरोजहस्ते धवलातारे गन्धमूल्यशोभे शरण्ये। भगवती हरिवल्लभे मनोज्ञे त्रिभुवननयने प्रसीद मह्यम्। नमस्ते नमस्ते श्री महालक्ष्मी तव सुप्रभातम्। लक्ष्मी सुप्रजा महालक्ष्मी पूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ भूयात् भूयो द्विपद्मा भयवरदाकरा। उत्तिष्ठोत्तिष्ठ श्रीनारायणी उत्तिष्ठ समुद्रराजतनया। उत्तिष्ठ पद्माक्षी पद्मनाभो मङ्गलं कुरु। श्रुत्यै नमोऽस्तु शुभकर्म फलप्रसूत्यै सर्वैश्वर्यं करम्। पद्मप्रिये पद्मिनी पद्महस्ते पद्मालये पद्मदलायताक्षी शरण्ये। नमोऽस्तु देवादिभिरश्चतायै नमोऽस्तु नन्दातवल्लभायै। श्रीमहालक्ष्मी तव सुप्रभातम्। सावित्री धात्री विधात्री अत्यादि प्रणवादि नमोन्ता चतुर्यन्ता मन्त्रा शरण्ये। हिरण्यरूपा स्वर्णमालिनी रजतप्रजा स्वर्णप्रभा। श्रीमहालक्ष्मी तव सुप्रभातम्। नमस्तेऽस्तु महामाये श्रीपीठे सुरपूजिते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते। शक्तै नमोऽस्तु सतप्रतनिकेतनायै। कृतवसति पद्मगा श्रीश्रियै नः शरण्ये। नमस्ते नमस्ते श्रीलक्ष्मी विष्णुपत्नी नमो नमः। लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीसौभाग्यधामेश्वरी। मातर्नमामि कमले कमलायताक्षे। श्रीलक्ष्मी वरदा विष्णुपत्नी श्रीमहालक्ष्मी प्रसीद सततं समतां शरण्ये शरण्ये। नमस्ते नमस्ते भगवती हरिवल्लभे। सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। श्रीमन्मन्दकटाक्षलब्धि विभव ब्रह्मेन्द्र गङ्गा कमले कमलाक्ष वल्लभे त्वं। करुणापूरतरङ्गितैरपाङ्गै श्रीमहालक्ष्मी तव सुप्रभातम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतप्रजा। चन्द्रां हिरण्मयीं लक्ष्मी जातवे मामापः। शुभां हिरण्यप्राकारं समुद्रतनयां पद्मासनास्थिते। देवी परब्रह्मस्वरूपिणी परमेशी। जगन्मातः महालक्ष्मी नमोऽस्तु ते। देवी साधु महाभागे महाभाग्यप्रदायकम्। श्वेताम्बरधरे देवी नानालङ्कारभूषिते। जगस्थिते जगन्माता महालक्ष्मी नमोऽस्तु ते। नमस्ते नमस्ते मन्त्रमूर्ते योगज्ञे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। नमस्ते नमस्ते श्री महालक्ष्मी तव सुप्रभातम्। नमस्ते गरुडारूढे ढोलासुरभयङ्करे। सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते। सरसिजनयने सरोजहस्ते धवलातारे गन्धमूल्यशोभे शरण्ये। भगवती हरिवल्लभे मनोज्ञे त्रिभुवननयने प्रसीद मह्यम्। नमस्ते नमस्ते श्री महालक्ष्मी तव सुप्रभातम्। लक्ष्मी सुप्रजा महालक्ष्मी पूर्वा संध्या प्रवर्तते। उत्तिष्ठ भूयात् भूयो द्विपद्मा भयवरदाकरा। उत्तिष्ठोत्तिष्ठ श्रीनारायणी उत्तिष्ठ समुद्रराजतनया। उत्तिष्ठ पद्माक्षी पद्मनाभो मङ्गलं कुरु। श्रुत्यै नमोऽस्तु शुभकर्म फलप्रसूत्यै सर्वैश्वर्यं करम्। पद्मप्रिये पद्मिनी पद्महस्ते पद्मालये पद्मदलायताक्षी शरण्ये। नमोऽस्तु देवादिभिरश्चतायै नमोऽस्तु नन्दातवल्लभायै। श्रीमहालक्ष्मी तव सुप्रभातम्। सावित्री धात्री विधात्री अत्यादि प्रणवादि नमोन्ता चतुर्यन्ता मन्त्रा शरण्ये। हिरण्यरूपा स्वर्णमालिनी रजतप्रजा स्वर्णप्रभा श्रीमहालक्ष्मी तव सुप्रभातम्। नमस्तेऽस्तु महामाये श्रीपीठे सुरपूजिते श्वेताम्बरधरे देवी नानालङ्कारभूषिते शक्तै नमोऽस्तु सतप्रतनिकेतनायै कृतवसति पद्मगा श्रीश्रियै नः शरण्ये। नमस्ते नमस्ते श्रीलक्ष्मी विष्णुपत्नी नमो नमः। लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीसौभाग्यधामेश्वरी मातर्नमामि कमले कमलायताक्षे श्रीलक्ष्मी वरदा विष्णुपत्नी श्रीमहालक्ष्मी प्रसीद सततं समतां शरण्ये शरण्ये। नमस्ते नमस्ते भगवती हरिवल्लभे सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। श्रीमन्मन्दकटाक्षलब्धि विभव ब्रह्मेन्द्र गङ्गा कमले कमलाक्ष वल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै श्रीमहालक्ष्मी तव सुप्रभातम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतप्रजा चन्द्रां हिरण्मयीं लक्ष्मी जातवे मामापः शुभां हिरण्यप्राकारं समुद्रतनयां पद्मासनास्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मातः महालक्ष्मी नमोऽस्तु ते। देवी साधु महाभागे महाभाग्यप्रदायकम् श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगस्थिते जगन्माता महालक्ष्मी नमोऽस्तु ते। नमस्ते नमस्ते मन्त्रमूर्ते योगज्ञे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। नमस्ते नमस्ते श्री महालक्ष्मी तव सुप्रभातम्। नमस्ते गरुडारूढे ढोलासुरभयङ्करे सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते। सरसिजनयने सरोजहस्ते धवलातारे गन्धमूल्यशोभे शरण्ये भगवती हरिवल्लभे मनोज्ञे त्रिभुवननयने प्रसीद मह्यम्। नमस्ते नमस्ते श्री महालक्ष्मी तव सुप्रभातम्। लक्ष्मी सुप्रजा महालक्ष्मी पूर्वा संध्या प्रवर्तते उत्तिष्ठ भूयात् भूयो द्विपद्मा भयवरदाकरा उत्तिष्ठोत्तिष्ठ श्रीनारायणी उत्तिष्ठ समुद्रराजतनया उत्तिष्ठ पद्माक्षी पद्मनाभो मङ्गलं कुरु। श्रुत्यै नमोऽस्तु शुभकर्म फलप्रसूत्यै सर्वैश्वर्यं करम् पद्मप्रिये पद्मिनी पद्महस्ते पद्मालये पद्मदलायताक्षी शरण्ये नमोऽस्तु देवादिभिरश्चतायै नमोऽस्तु नन्दातवल्लभायै श्रीमहालक्ष्मी तव सुप्रभातम्। सावित्री धात्री विधात्री अत्यादि प्रणवादि नमोन्ता चतुर्यन्ता मन्त्रा शरण्ये हिरण्यरूपा स्वर्णमालिनी रजतप्रजा स्वर्णप्रभा श्रीमहालक्ष्मी तव सुप्रभातम्। नमस्तेऽस्तु महामाये श्रीपीठे सुरपूजिते श्वेताम्बरधरे देवी नानालङ्कारभूषिते शक्तै नमोऽस्तु सतप्रतनिकेतनायै कृतवसति पद्मगा श्रीश्रियै नः शरण्ये। नमस्ते नमस्ते श्रीलक्ष्मी विष्णुपत्नी नमो नमः। लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीसौभाग्यधामेश्वरी मातर्नमामि कमले कमलायताक्षे। श्रीलक्ष्मी वरदा विष्णुपत्नी श्रीमहालक्ष्मी प्रसीद सततं समतां शरण्ये शरण्ये। नमस्ते नमस्ते भगवती हरिवल्लभे सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। श्रीमन्मन्दकटाक्षलब्धि विभव ब्रह्मेन्द्र गङ्गा कमले कमलाक्ष वल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै श्रीमहालक्ष्मी तव सुप्रभातम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतप्रजा चन्द्रां हिरण्मयीं लक्ष्मी जातवे मामापः शुभां हिरण्यप्राकारं समुद्रतनयां पद्मासनास्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मातः महालक्ष्मी नमोऽस्तु ते। देवी साधु महाभागे महाभाग्यप्रदायकं श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगस्थिते जगन्माता महालक्ष्मी नमोऽस्तु ते। नमस्ते नमस्ते मन्त्रमूर्ते योगज्ञे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। नमस्ते नमस्ते श्री महालक्ष्मी तव सुप्रभातम्। नमस्ते गरुडारूढे ढोलासुरभयङ्करे सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते। सरसिजनयने सरोजहस्ते धवलातारे गन्धमूल्यशोभे शरण्ये भगवती हरिवल्लभे मनोज्ञे त्रिभुवननयने प्रसीद मह्यम्। नमस्ते नमस्ते श्री महालक्ष्मी तव सुप्रभातम्। लक्ष्मी सुप्रजा महालक्ष्मी पूर्वा संध्या प्रवर्तते। उत्तिष्ठ भूयात् भूयो द्विपद्मा भयवरदाकरा। उत्तिष्ठोत्तिष्ठ श्रीनारायणी उत्तिष्ठ समुद्रराजतनया। उत्तिष्ठ पद्माक्षी पद्मनाभो मङ्गलं कुरु। श्रुत्यै नमोऽस्तु शुभकर्म फलप्रसूत्यै सर्वैश्वर्यं करम्। पद्मप्रिये पद्मिनी पद्महस्ते पद्मालये पद्मदलायताक्षी शरण्ये। नमोऽस्तु देवादिभिरश्चतायै नमोऽस्तु नन्दातवल्लभायै। श्रीमहालक्ष्मी तव सुप्रभातम्। सावित्री धात्री विधात्री अत्यादि प्रणवादि नमोन्ता चतुर्यन्ता मन्त्रा शरण्ये। हिरण्यरूपा स्वर्णमालिनी रजतप्रजा स्वर्णप्रभा। श्रीमहालक्ष्मी तव सुप्रभातम्। नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते। शक्तै नमोऽस्तु सतप्रतनिकेतनायै। कृतवसति पद्मगा श्रीश्रियै नः शरण्ये। नमस्ते नमस्ते श्रीलक्ष्मी विष्णुपत्नी नमो नमः। लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीसौभाग्यधामेश्वरी मातर्नमामि कमले कमलायताक्षे। श्रीलक्ष्मी वरदा विष्णुपत्नी श्रीमहालक्ष्मी प्रसीद सततं समतां शरण्ये शरण्ये। नमस्ते नमस्ते भगवती हरिवल्लभे। सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। श्रीमन्मन्दकटाक्षलब्धि विभव ब्रह्मेन्द्र गङ्गा कमले कमलाक्ष वल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै श्रीमहालक्ष्मी तव सुप्रभातम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतप्रजां चन्द्रां हिरण्मयीं लक्ष्मी जातवे मामापः शुभां हिरण्यप्राकारं समुद्रतनयां पद्मासनास्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मातः महालक्ष्मी नमोऽस्तु ते। देवी साधु महाभागे महाभाग्यप्रदायकम् श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगस्थिते जगन्माता महालक्ष्मी नमोऽस्तु ते। नमस्ते नमस्ते मन्त्रमूर्ते योगज्ञे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। नमस्ते नमस्ते श्री महालक्ष्मी तव सुप्रभातम्। नमस्ते गरुडारूढे ढोलासुरभयङ्करे सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते। सरसिजनयने सरोजहस्ते धवलातारे गन्धमूल्यशोभे शरण्ये भगवती हरिवल्लभे मनोज्ञे त्रिभुवननयने प्रसीद मह्यम्। नमस्ते नमस्ते श्री महालक्ष्मी तव सुप्रभातम्। लक्ष्मी सुप्रजा महालक्ष्मी पूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ भूयात् भूयो द्विपद्मा भयवरदाकरा। उत्तिष्ठोत्तिष्ठ श्रीनारायणी उत्तिष्ठ समुद्रराजतनया। उत्तिष्ठ पद्माक्षी पद्मनाभो मङ्गलं कुरु। श्रुत्यै नमोऽस्तु शुभकर्म फलप्रसूत्यै सर्वैश्वर्यं करम्। पद्मप्रिये पद्मिनी पद्महस्ते पद्मालये पद्मदलायताक्षी शरण्ये। नमोऽस्तु देवादिभिरश्चतायै नमोऽस्तु नन्दातवल्लभायै। श्रीमहालक्ष्मी तव सुप्रभातम्। सावित्री धात्री विधात्री अत्यादि प्रणवादि नमोन्ता चतुर्यन्ता मन्त्रा शरण्ये। हिरण्यरूपा स्वर्णमालिनी रजतप्रजा स्वर्णप्रभा। श्रीमहालक्ष्मी तव सुप्रभातम्। नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते। शक्तै नमोऽस्तु सतप्रतनिकेतनायै। कृतवसति पद्मगा श्रीश्रियै नः शरण्ये। नमस्ते नमस्ते श्रीलक्ष्मी विष्णुपत्नी नमो नमः। लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीसौभाग्यधामेश्वरी। मातर्नमामि कमले कमलायताक्षे। श्रीलक्ष्मी वरदा विष्णुपत्नी श्रीमहालक्ष्मी प्रसीद सततं समतां शरण्ये शरण्ये। नमस्ते नमस्ते भगवती हरिवल्लभे। सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। श्रीमन्मन्दकटाक्षलब्धि विभव ब्रह्मेन्द्र गङ्गा कमले कमलाक्ष वल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै श्रीमहालक्ष्मी तव सुप्रभातम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतप्रजां चन्द्रां हिरण्मयीं लक्ष्मी जातवे मामापः। शुभां हिरण्यप्राकारं समुद्रतनयां पद्मासनास्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मातः महालक्ष्मी नमोऽस्तु ते। देवी साधु महाभागे महाभाग्यप्रदायकम् श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगस्थिते जगन्माता महालक्ष्मी नमोऽस्तु ते। नमस्ते नमस्ते मन्त्रमूर्ते योगज्ञे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। नमस्ते नमस्ते श्री महालक्ष्मी तव सुप्रभातम्। नमस्ते गरुडारूढे ढोलासुरभयङ्करे सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते। सरसिजनयने सरोजहस्ते धवलातारे गन्धमूल्यशोभे शरण्ये भगवती हरिवल्लभे मनोज्ञे त्रिभुवननयने प्रसीद मह्यम्। नमस्ते नमस्ते श्री महालक्ष्मी तव सुप्रभातम्। लक्ष्मी सुप्रजा महालक्ष्मी पूर्वा संध्या प्रवर्तते। उत्तिष्ठ भूयात् भूयो द्विपद्मा भयवरदाकरा। उत्तिष्ठोत्तिष्ठ श्रीनारायणी उत्तिष्ठ समुद्रराजतनया। उत्तिष्ठ पद्माक्षी पद्मनाभो मङ्गलं कुरु। श्रुत्यै नमोऽस्तु शुभकर्म फलप्रसूत्यै सर्वैश्वर्यं करम्। पद्मप्रिये पद्मिनी पद्महस्ते पद्मालये पद्मदलायताक्षी शरण्ये। नमोऽस्तु देवादिभिरश्चतायै नमोऽस्तु नन्दातवल्लभायै। श्रीमहालक्ष्मी तव सुप्रभातम्। सावित्री धात्री विधात्री अत्यादि प्रणवादि नमोन्ता चतुर्यन्ता मन्त्रा शरण्ये। हिरण्यरूपा स्वर्णमालिनी रजतप्रजा स्वर्णप्रभा। श्रीमहालक्ष्मी तव सुप्रभातम्। नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते। शक्तै नमोऽस्तु सतप्रतनिकेतनायै। कृतवसति पद्मगा श्रीश्रियै नः शरण्ये। नमस्ते नमस्ते श्रीलक्ष्मी विष्णुपत्नी नमो नमः। लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीसौभाग्यधामेश्वरी। मातर्नमामि कमले कमलायताक्षे। श्रीलक्ष्मी वरदा विष्णुपत्नी श्रीमहालक्ष्मी प्रसीद सततं समतां शरण्ये शरण्ये। नमस्ते नमस्ते भगवती हरिवल्लभे। सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। श्रीमन्मन्दकटाक्षलब्धि विभव ब्रह्मेन्द्र गङ्गा कमले कमलाक्ष वल्लभे त्वम्। करुणापूरतरङ्गितैरपाङ्गै श्रीमहालक्ष्मी तव सुप्रभातम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतप्रजा। चन्द्रां हिरण्मयीं लक्ष्मी जातवे मामापः। शुभां हिरण्यप्राकारं समुद्रतनयां पद्मासनास्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मातः महालक्ष्मी नमोऽस्तु ते। देवी साधु महाभागे महाभाग्यप्रदायकम् श्वेताम्बरधरे। सुभूषिते। जगस्थिते जगन्मात महालक्ष्मी नमोऽस्तु ते। नमस्ते नमस्ते मन्त्रमूर्ते योगज्ञे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। नमस्ते नमस्ते श्री महालक्ष्मी तव सुप्रभातम्। नमस्ते गरुडारूढे ढोलासुरभयङ्करे सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते। सरसिजनयने सरोजहस्ते धवलातारे गन्धमूल्यशोभे शरण्ये भगवती हरिवल्लभे मनोज्ञे त्रिभुवननयने प्रसीद मह्यम्। नमस्ते नमस्ते श्री महालक्ष्मी तव सुप्रभातम्। लक्ष्मी सुप्रजा महालक्ष्मी पूर्वा संध्या प्रवर्तते। उत्तिष्ठ भूयात् भूयो द्विपद्मा भयवरदाकरा। उत्तिष्ठोत्तिष्ठ श्रीनारायणी उत्तिष्ठ समुद्रराजतनया। उत्तिष्ठ पद्माक्षी पद्मनाभो मङ्गलं कुरु। श्रुत्यै नमोऽस्तु शुभकर्म फलप्रसूत्यै सर्वैश्वर्यं करम्। पद्मप्रिये पद्मिनी पद्महस्ते पद्मालये पद्मदलायताक्षी शरण्ये। नमोऽस्तु देवादिभिरश्चतायै नमोऽस्तु नन्दातवल्लभायै। श्री महालक्ष्मी तव सुप्रभातम्। सावित्री धात्री विधात्री अत्यादि प्रणवादि नमोन्ता चतुर्यन्ता मन्त्रा शरण्ये। हिरण्यरूपा स्वर्णमालिनी रजतप्रजा स्वर्णप्रभा। श्री महालक्ष्मी तव सुप्रभातम्। नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते। शक्तै नमोऽस्तु सतप्रतनिकेतनायै। कृतवसति पद्मगा श्रीश्रियै नः शरण्ये। नमस्ते नमस्ते श्रीलक्ष्मी विष्णुपत्नी नमो नमः। लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीसौभाग्यधामेश्वरी। मातर्नमामि कमले कमलायताक्षे। श्रीलक्ष्मी वरदा विष्णुपत्नी श्रीमहालक्ष्मी प्रसीद सततं समतां शरण्ये शरण्ये। नमस्ते नमस्ते भगवती हरिवल्लभे। सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। श्रीमन्मन्दकटाक्षलब्धि विभव ब्रह्मेन्द्र गङ्गा कमले कमलाक्ष वल्लभे त्वम्। करुणापूरतरङ्गितैरपाङ्गै श्रीमहालक्ष्मी तव सुप्रभातम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतप्रजा। चन्द्रां हिरण्मयीं लक्ष्मी जातवे मामापः। शुभां हिरण्यप्राकारं समुद्रतनयां पद्मासनास्थिते। देवी परब्रह्मस्वरूपिणी परमेशी। जगन्मातः महालक्ष्मी नमोऽस्तु ते। देवी साधु महाभागे महाभाग्यप्रदायकम्। श्वेताम्बरधरे देवी नानालङ्कारभूषिते। जगस्थिते जगन्मात महालक्ष्मी नमोऽस्तु ते। नमस्ते नमस्ते मन्त्रमूर्ते योगज्ञे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। नमस्ते नमस्ते श्री महालक्ष्मी तव सुप्रभातम्। नमस्ते गरुडारूढे ढोलासुरभयङ्करे। दुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। सरसिजनयने सरोजहस्ते धवलातारे गन्धमूल्यशोभे शरण्ये भगवती हरिवल्लभे मनोज्ञे त्रिभुवननयने प्रसीद मह्यम्। नमस्ते नमस्ते श्री महालक्ष्मी तव सुप्रभातम्। लक्ष्मी सुप्रजा महालक्ष्मी पूर्वा संध्या प्रवर्तते। उत्तिष्ठ भूयात् भूयो द्विपद्मा भयवरदाकरा। उत्तिष्ठोत्तिष्ठ श्रीनारायणी उत्तिष्ठ समुद्रराजतनया। उत्तिष्ठ पद्माक्षी पद्मनाभो मङ्गलं कुरु। श्रुत्यै नमोऽस्तु शुभकर्म फलप्रसूत्यै सर्वैश्वर्यं करम्। पद्मप्रिये पद्मिनी पद्महस्ते पद्मालये पद्मदलायताक्षी शरण्ये। नमोऽस्तु देवादिभिरश्चतायै नमोऽस्तु नन्दातवल्लभायै। श्रीमहालक्ष्मी तव सुप्रभातम्। सावित्री धात्री विधात्री अत्यादि प्रणवादि नमोन्त चतुर्यन्त।